श्री आञ्जनेय नवरत्नमाला स्तोत्रम्। माणिक्यम्। ततो रावणानीतायः सीतायः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि। मुत्यम्। यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्दाक्ष्यं सकर्मसु न सीदति। प्रवालम्। अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। मरकतम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्मै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिनेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। पुष्यरागम्। प्रियान्न सम्भवेद्दुःखम् अप्रियादधिकं भयं ताभ्यं हि ये वियुज्यन्ते नमस्तेषां महात्मनाम्। हीरकम्। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। इन्द्रनीलम्। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। गोमेदिकम्। यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं शीतो भव हनुमतः। वैढूर्यम्। निवृत्तवनवासन्तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम्। इति श्री आञ्जनेय नवरत्नमाला स्तोत्रम्।